वज्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागं च स्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः अथ व्यदादिसर्गसंयुक्तं कीलकं चतुर्विधपुरुषार्धसिद्ध्यर्देवी योगः षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वरदिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्र प्रणेतारं श्रीसूर्यनारायणं ययेवं वेद स वै ब्राह्मणः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सूर्य आत्मा जगतस्तस्तुषश्च सूर्याद्वै कल्विमानि भूतानि जायन्ते सूर्याद्यज्ञः पर्जन्योन्नमात्मा नमस्ते आदित्या त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमनर्वासि त्वमेव सर्वं छन्दोऽसि आदित्याद्वायुर्जायते आदित्याद्भूमिर्जायते आदित्यादापो जायन्ते आदित्याज्योतिर्जायते आदित्याद्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपति असावादित्यो ब्रह्म आदित्यो अन्तःकरणमनोबुद्धिचित्ताहङ्काराः आदित्यो वैरामसमानो दानोपानः प्राणः आदित्यो वै श्रोत्रत्वक्चक्षूरसनग्राणाः आदित्यो वै वाक्पाणिपादपायुपस्ताः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमनविसर्गानन्दाः आनन्दमयो विज्ञानमयो विज्ञानगण आदित्यः नमो मित्राय भानवे मृत्योर्मापाहि राजिष्णवे विश्वहेतवे नमः सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च
चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्दाता ददातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्य प्रचोदयात् सविता पुरस्तात् सविता पश्चात्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वदा दिगं सवितानो रासताम् दीर्घमायुः ओमित्येकाक्षरम् ब्रह्मा गृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हरः जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभक्ष्य भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित सम्भाषणात् पूतो भवति असत् सम्भाषणात् पूतो भवति मध्याह्ने सूर्याभिमुख पटेत् सद्योत्पन्न पञ्चमहापातकात् प्रमुच्यते सैषा सावित्रीम् विद्याम् न किञ्चिदपि न कस्मैश्चित् प्रसञ्चयेत् ययेताम् महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्धम् लभते त्रिकालमेतज्जप्त्वा कृतशतफलमवाप्नोति हस्तादित्ये जपति स महामृत्युम् तरति स महामृत्युम् तरति य एवम् वेद इत्युपनिषत् भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागम् च स्तनुभिः व्यशेम देवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धश्रवः।